शुकम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेोत्तमकल्मषम् पराशरात्मजं वन्दे शुकतासं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै निधये वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरम् किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् सुवन्तमच्चन्त प्राप्नुयुर्वा न वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् सुवन्नाम सहस्रेण पुरुषस्तदतो स्थितः त्वमेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् सुवन्नमस्यम् चयजमाणस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेन् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् केष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् तवैरत्यैन्न सदा परमम् व्यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो वेयत्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभि परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देव की सु अमुतांशोद्भवो बीजम् कृतामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः धर इत्यत्र क्षोभ्य इति नेत्रम् त्रिसामासामजसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्र नाम जटेगः ज्ञानम् श्रीयोजङ्गदेशे शुचिमणि मौक्तिकानाम् माला तृप्तासनस्य शुभ्रैरभ्रैरभ्रैरुपरि विरचितैर्मुक्तभीष वर्षैः आनन्दीनः पुण्यादरिणैन गदा शङ्ख पाणि मुकुङ्गः भूःपादौ यस्य नाभिर्वीरसुरनिलश्चन्द्र सूर्यौ च नेत्रे कन्नावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेऽयमद्भिः अन्तस्थम् यस्य विश्वम् भोगि चित्तम् रं रम्यते तं त्रिभुवन विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताहारं भुजल शयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि वन्दे सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवाकम् श्रीवत्साङ्कं कुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकाय द्राक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूताणामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीत कुण्डलं सपीतवत् सरसि हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहास नूतनी आसीनवम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षम् ऋक्मिणी सत्यभामाभ्यां च हितं कृष्णमश्रे विश्वं विष्णुम् नषकारो भूतभव्यभवत् प्रभुः भूतदृग्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भव भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्यपुष्कराक्षोमः स्वनः अनादिनिध नो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरोद्ध्रुवः अग्राश्याश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणरप्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगद्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः

अमोघ पुण्डरीकाक्षो वृष कर्मा वृषाकृतिः रुद्रो बहु शिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृत शाश्वतस्थानुर्वराोहो मह तपाः सर्वदसर्व विद्वानुर्विश्वरवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्ष कृतासः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः द्विजः अनभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु शुचिरूर्जितः अतीन्द्रः सङ्ग्रहस्तर्गो धृतात्मानि यमो यमः सेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर्मद्युतिः महा अनिर्देश्य वपुश्रीमानमे आत्मा महादृभुति महे श्वासो मही भक्तः श्रीनिवासस्ततिः सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्सु तपः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहस्कन्धाता सन्धिमान् स्थिरः अजो दुर्मस्ता विश्रुदात्मा सुरा गुरुगुरुतमो धाव्यः सत्यपराक्रमः निमिटो निमिष सग् वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत् सहस्र पर आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अगस्संवत्तकोगन्धिरहिरो धरणीधरः सुप्रसादप्रसन्नात्मा विश्व विश्वभुक् सत्कर्ता सृतसाधु जन्धुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृचुजिः सिद्धार्थ सिद्धसङ्कल्पसिद्धिसिद्धिधाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोधरः स्वध्वनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्नी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिमिष्टप्रकाशनः ओजस्तेजोद्युतिजर प्रकाशात्मा प्रतापणः सिद्धस्पष्टाक्षरो मन्त्रश्चन्द्राम् शुभास्तर अमृतांशुद्भवो भानुश्यधबिन्धुः सुरेश्वरः औषधम् जग तत्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामप्रदप्रभुः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् शिष्टो विशिष्ट शिष्टेन तत् शिष्ट शिखण्डीजघुषो वृषः क्रोधः क्रोध कृतविश्वबाहुर्महीधरः अच्युतप्रतिथ प्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः कन्दस्कन्दधरो धुर्यो वरदौ वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षपद्मगर्भशरीरभृति महद्भिवृद्धो वृद्धास्मा महाक्षोगरुडध्वजः अतुलश्शरभो भीमः समयज्ञो हविधरिः सर्वलक्षणलक्षण्यो लक्ष्मीपान्तमितिञ्जयः तिक्षरोहितो मार्गो हेतुर्गामोदरस्थः महीधरो महाभागो वेगवानविदाशनः उद्भवः क्षोभणो देवः श्रीगद्भक्तेश्वरः करणम् कारणम् कर्ता विकर्ता दहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परधिपरमस्पष्टतुष्टपुष्टशुभेक्षणः मो विरामो विरतो मार्गो मार्दो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणदप्रणव पृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षयः ऋतुस्तु परिग्रह परमेष्ठीपरिग्रहः उग्रसंगत्तरो दक्षो विश्रामो विश्वदक्षिणः रिस्तारस्थावरस्थानुप्रमाणम् बीजमव्ययम् अथो नो महाकोशो महाभोगो महाधनः अनिर्विन्यस्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्रने निर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञैद्यो मेज्ञश्च क्रतुस्सत्त्वम् तदाङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तमम् सुव्रदस् सुखत् सूक्ष्म सुघोषस्तु खरस्व हृदि मनोहरोधिक्रोधो वीरबाहुर्विदारणः स्वापन स्ववचो व्यापीनैतात्मानैकर्म कृतरो वक्तलो वक्त्री रक्तभोधनेश्वरः धर्मसुग्धर्म कृधर्मी दलसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता श्रुतलक्षणः गभस्ति दे निस्तत्तस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्ररो गोपतिर्गोप्ताज्ञानः सोमपो मृतकः सोमपुरुदिपुरुदत्तमः विनयो जय सत्यसन्धो दासार्घस्सात्वम्पतिः जीवो विनयि दासाक्षी मुकुन्दो निरविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घ स्वाभाव्यो धिरामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेण कनकङ्किनी सुख्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गो जिरकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनोः भगवान् बलहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सनिष्ठुगति सप्तमः सुधन्वा दिवस्पृक् सर्वदृत्यासो वाचस्पतिरयो निजः कृता मासामदसाम निर्वाणम् भेषयम् भृषज संन्यासवृक्षमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्टा कुमुद कुवलेशयः गोहितो गोपदे गोक्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप प्राक्षेम शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीर श्रीर श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वनन्दो नन्दि ज्योतिर्गणेश्वरः विहिदात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशत स्थिरः भूषयो भूषणो भूसिर्विशोकश्च शोकनाशनः अत्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम् नोपित विक्रमः कालनेमिनिभावीरशौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म नृद्ब्रह्म ब्रह्म ब्रह्म निवर्धनः ब्रह्म नि ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाकतुम् महायज्ञ महायज्ञो महाहविः संव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाहविः सज्जति सत्कृतिस्तत्ता सद्भूतिस्तत्परायणः शूरसेनो यदुश्रेष्ठस्सन्निवासस्वयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्चनः एव नैकस्थवर्त किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गी श्रीरः विषमशून्यो घृता क्षीरजश्च माने भारदो मान्यो लोक स्वामी सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेनो वृषोद्युतिधरः सर्वशत्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर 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 चतुर्भावश्चतुर्वेद विवेकपात् समावत्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतन्तुष्टम्